संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। इस पाठ में हम एक नवीन विषय पर जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां सुस्वागतम्। पूर्वतनदिने वयं चितिचन निपातयोः अभ्यासं कृतवन्तः। अद्य अन्यं कञ्चन नूतनम् अंशं जानीमः। इदानीं कानिचन वाक्यानि अहं वदामि, तानि ध्यानेन शृण्वन्तु। बालकः मार्गे गच्छन् अस्ति। छात्रः पुस्तके लिखन् अस्ति। गुरुः छात्रान् पाठयन् अस्ति। पिता मन्त्रं पठन् अस्ति। बालः मोदकं खादन् अस्ति। इदानीं मया यानि वाक्यानि उक्तानि तेषु सर्वत्र खादन्, गच्छन्, पठन्, लिखन् इति पदानि सन्ति। एतानि वाक्यानि वर्तमानकाले सन्ति, परम् अत्र कश्चन विशेषः अपि अस्ति। इदानीं बालकः मोदकं खादन् अस्ति। छात्रः पुस्तके लिखन् अस्ति। एतयोः वाक्ययोः खादन्, लिखन् इति पदे स्तः। अत्र क्रिया आरब्धा परन्तु न समाप्ता अस्ति। बालकः लेखितुम् आरब्धवान् परन्तु लेखनक्रिया न समाप्ता। तथैव मोदकं खादति सः, इदानीमपि खादति। खादनक्रिया न समाप्ता अस्ति। खादनक्रिया इदानीं प्रचलति। इत्युक्ते वर्तमानकालम् एतानि वाक्यानि वदन्ति, परन्तु क्रिया एतावत्पर्यन्तं न समाप्ता अस्ति। पश्यन्तु, कानिचन उदाहरणानि अहम् अत्र फलके लिखामि। एतानि पदानि भवन्तः जानन्ति। एतानि लट्लकारे क्रियापदरूपाणि सन्ति। प्रथमपुरुष एकवचनान्तानि रूपाणि एतानि। लिखति, गच्छति, खादति इति एतानि। लिखति इत्यस्य लिखन् इति एकं रूपम् अत्र लिखितमस्ति। गच्छति इत्यस्य गच्छन् इति रूपम्। खादति इत्यस्य खादन् इति रूपम्। लिखन्, गच्छन्, खादन् इति एतानि रूपाणि शत्रन्तानि रूपाणि भवन्ति। तानि शत्रन्तानि रूपाणि सन्ति। अत्र लिख धातोः शत्र इति प्रत्ययः योजितः। लिख इत्यस्य शत्र इति प्रत्ययः योजितः, परन्तु अस्मिन् शत्र प्रत्यये केवलम् अत् इत्येतत् अवशिष्यते। लिख धातोः अत् योजनेन लिखत् इति रूपं भवति।
एतत् प्रातिपदिकं रूपम् अस्य प्रातिपदिकरूपस्य विभक्तिं योजयित्वा लिखन् इति पुल्लिङ्गे प्रथमा एकवचनान्तं रूपं भवति। तथैव गमधातोः शतृ प्रत्ययस्य योजनेन गच्छन् इति पुल्लिङ्गे प्रथमा विभक्त्यन्तं रूपं भवति। तथैव च खाद धातोः शतृ प्रत्ययस्य योजनेन खादन् इति पुल्लिङ्गे प्रथमा एकवचनान्तं रूपं सिद्ध्यति। एतानि रूपाणि क्रियापद रूपाणि लकार रूपाणि। एतेषु अपि रूपेषु क्रिया अस्ति, परन्तु इदानीं मया उक्तम् एतानि पुल्लिङ्गरूपाणि प्रथमा विभक्तौ एकवचनान्ते च सन्ति इति मया उक्तं। तर्हि किं भवति? एतानि रूपाणि विशेषणरूपेण वाक्ये प्रयुज्यन्ते। पूर्वम् उक्तानि वाक्यानि स्मरामः। बालकः पुस्तके लिखन् अस्ति। बालकः इति शब्दः पुल्लिङ्गः शब्दः, अतः लिखन् इति शत्रन्तं रूपमपि तस्य विशेषणतया पुल्लिङ्गं प्राप्नोति। एवमेव छात्रः गच्छन् अस्ति इति वदामः चेत् छात्रः इति पुल्लिङ्गरूपानुसारेण गच्छन् इत्येतदपि पदं पुल्लिङ्गे प्रथमैकवचनान्ते भवति। धातोः शत्रन्तं रूपं कथं सिद्ध्यति इति ज्ञातं वा? आम्, ज्ञातम्। खादन्, गच्छन्, पठन्, पृच्छन् आदि शत्रु प्रत्ययांत रूप है। वर्तमान में इनका प्रयोग किया गया है। क्रिया आरंभ हो चुकी है लेकिन अभी समाप्त नहीं हुई है। इस संदर्भ में इसका प्रयोग होता है, जैसे बालकः मोदकं खादन् अस्ति, छात्रः पुस्तके लिखन् अस्ति। यहाँ खाना या लिखना आरंभ हो चुका है लेकिन अभी समाप्त नहीं हुआ है। इदानीम् एकम् अभ्यासं कुर्मः। अहं कानिचन लट्लकाररूपाणि एतादृशानि लिखति, गच्छति, खादति इत्येतादृशानि रूपाणि वदामि। एकैकस्य रूपस्य शत्रन्तं रूपं किं भवति इति भवद्भिः वक्तव्यम्। पठति, पठन्, क्रीडति, क्रीडन्, पृच्छति, पृच्छन्, भवति, भवन्, त्यजति, त्यजन्, क्षालयति, क्षालयन्, उपविशति, उपविशन्, तिष्ठति। तिष्ठन्। समीचीनम्। इदानीं शत्रन्तरूपं कथं भवति इति ज्ञातवन्तः। अब तक हमने शत्रंत पुल्लिंग एक वचन रूपों का अभ्यास किया। अग्रे एतेषां रूपाणां वाक्ये कथं प्रयोगः भवति इति जानीमः। पश्यन्तु, बालकः शृणोति। अत्र अस्मिन् वाक्ये शत्रन्तस्य प्रयोगः करणीयः चेत् अहम् एवं वदामि, बालकः शृण्वन् अस्ति। बालकः शृण्वन् अस्ति। एवमेव कलाकारः वादयति। कलाकारः वादयन् अस्ति। कलाकारः किं कुर्वन् अस्ति? वादयन् अस्ति। समीचीनम्। भक्तः नमति। भक्तः किं करोति? नमति अस्ति। बालकः पृच्छति। बालकः किं कुर्वन् अस्ति? बालकः पृच्छन् अस्ति। रजकः क्षालयति। रजकः किं कुर्वन् अस्ति? रजकः क्षालयन् अस्ति। एवमेव अन्यानि वाक्यानि परिवर्तनीयानि। अहं कानिचन वाक्यानि ददामि, तानि शत्रन्तं रूपं संयोज्य परिवर्त्य वदन्तु। रामः
जिघ्रति, रामः जिघ्रन् अस्ति इति। एवमेव शिष्टानि वाक्यानि एकैकं भवन्तः परिवर्त्य वदन्तु। भक्तः नमति, भक्तः नमन् अस्ति, तरुणः पश्यति, तरुणः पश्यन् अस्ति, शिशुः हसति, शिशुः हसन् अस्ति, कपिः आरोहति, कपिः आरोहन् अस्ति, शिशुः रोदिति, शिशुः रुदन् अस्ति, गुरुः उपदिशति, गुरुः उपदिशन् अस्ति, वृद्धः गच्छति, वृद्धः गच्छन् अस्ति, मुकुन्दः गायति, मुकुन्दः गायन् अस्ति, नागेशः लिखति। नागेशः लिखन् अस्ति। समीचीनम्। अत्र पश्यन्तु, मुनिः शिष्यान् उपदिशन् अस्ति। मुनिः किं कुर्वन् अस्ति? मुनिः शिष्यान् उपदिशन् अस्ति। गुरुः किं कुर्वन् अस्ति? गुरुः छात्रान् पाठयन् अस्ति। गायकः किं कुर्वन् अस्ति? गायकः गीतं गायन् अस्ति। चित्रकारः किं कुर्वन् अस्ति? चित्रकारः चित्रं लिखन् अस्ति। भिक्षुकः किं कुर्वन् अस्ति? भिक्षुकः भिक्षां याचन् अस्ति। विदूषकः किं करोति? किमपि प्रदर्शयति। विदूषकः किं कुर्वन् अस्ति वदन्तु? विदूषकः किमपि प्रदर्शयन् अस्ति। अस्मिन् चित्रे अध्यापकः अस्ति, छात्रः अस्ति। अध्यापकः छात्राय पुस्तकं यच्छति। अध्यापकः किं कुर्वन् अस्ति? अध्यापकः छात्राय पुस्तकं यच्छन् अस्ति। अस्मिन् चित्रे एकलव्यः अस्ति। अत्र द्रोणाचार्यः अस्ति। द्रोणाचार्यः एकलव्यात् गुरुदक्षिणां स्वीकरोति। सः कां गुरुदक्षिणां स्वीकरोति? एकलव्यः स्वाम् अङ्गुलीमेव कर्तयित्वा गुरुदक्षिणां ददाति। एकलव्यः किं कुर्वन् अस्ति? अङ्गुलीं कर्तयन् अस्ति। एकलव्यः किं कुर्वन् अस्ति? एकलव्यः अङ्गुलीं कर्तयन् अस्ति। अस्मिन् चित्रे कश्चन सौचिकः अस्ति। सः किं करोति? सीवनं करोति। सौचिकः किं कुर्वन् अस्ति? सौचिकः सीवयन् अस्ति। सौचिकः सीव्यन् अस्ति। सौचिकः सीव्यन् अस्ति। नो चेत् सौचिकः सीवनं कुर्वन् अस्ति। सौचिकः सीव्यन् अस्ति अथवा सौचिकः सीवनं कुर्वन् अस्ति। अत्र कश्चन पुरुषः दृश्यते। सः विक्रयणं करोति। फलानां विक्रयणं करोति। सः किं कुर्वन् अस्ति? पुरुषः फलानां विक्रयणं कुर्वन् अस्ति। अत्र कश्चन शुनकः अपि अस्ति। सः किं करोति? शुनकः पश्यन् अस्ति। शुनकः पश्यन् अस्ति। किमपि खादितुं लभ्यते वा इति शुनकः पश्यन् अस्ति। एतावत् पर्यन्तम् अस्माभिः पुल्लिङ्गे प्रथमा विभक्त्यन्तानि, एकवचनान्तानि रूपाणि, शत्रन्तरूपाणि ज्ञातानि। इदानीम् एकैकं शत्रन्तं रूपं वाक्ये प्रयुज्य एकैकः, एकैका वा एकैकं वाक्यं वदन्तु। भवती वदति वा?
शिशुः क्षीरं पिबन् अस्ति। चित्रकारः चित्रं लिखन् अस्ति। समीचीनं। भवती वदतु। नागेन्द्रमहोदयः श्रद्धया दूरदर्शनं पश्यन् अस्ति। समीचीनं। देवालये अर्चकः पूजयन् अस्ति। रामः गानं गायन् अस्ति। बालकः पाठं पठन् अस्ति। नर्तकः नृत्यन् अस्ति। समीचीनं। भवती वदतु। बालकः पद्यं लिखन् अस्ति। राकेशः हसन् अस्ति। समीचीनं। भवती वदतु। मम पुत्रः क्रीडन् अस्ति। वृद्धः अरण्यं गच्छन् अस्ति। इदानीं शत्रन्तरूपाणां वाक्येषु कथं प्रयोगः भवति इत्येतत् सम्यक् ज्ञातवन्तः। कदाचित् वयं शत्रन्तस्य उपयोगेन वाक्यद्वयं योजयितुम् अपि शक्नुमः। यथा बालकः मार्गे गच्छति। गमनसमये सः किमपि खादति। बालकः फलं खादति तथैव मार्गे गच्छति। इदानीम् अत्र क्रियाद्वयम् अस्ति। बालकः किं किं करोति? बालकः खादति, फलं खादति, अपि च मार्गे गच्छति च। गमनसमये सः खादति। एतत् शत्रन्तस्य उपयोगेन कथं वक्तुं शक्यते इति चेत् बालकः फलं खादन् गच्छति। बालकः फलं खादन् मार्गे गच्छति। एवमेव इदानीम् अन्यानि वाक्यानि योजयामः। अत्र पत्रे कानिचन वाक्यानि सन्ति। एतानि पश्यन्तु। भक्तः पुष्पम् आनयति नमति। एतदेव वाक्यं वयम् एवमपि वक्तुं शक्नुमः। भक्तः पुष्पम् आनयन् नमति। क्रियाद्वयं योजयित्वा एकेनैव वाक्येन वक्तुं शक्यते। तथैव इमानि वाक्यानि अहं पठामि। भवन्तः पूर्वतनक्रियायाः शत्रन्तप्रयोगं कृत्वा वाक्यद्वयं योजयित्वा वदन्तु। वानरः खादति, वृक्षम् आरोहति। वानरः खादन् वृक्षम् आरोहति। रजकः वस्त्रं क्षालयति, कथयति। रजकः वस्त्रं क्षालयन् कथयति। शिक्षकः पाठं विवृणोति, प्रश्नं पृच्छति। शिक्षकः पाठं विवृण्वन् प्रश्नं पृच्छति। बालकः कथां शृणोति, हसति। बालकः कथां शृण्वन् हसति। अग्रे अपि वाक्यानि सन्ति। एतेषां वाक्यानाम् अपि एवमेव परिवर्तनं कर्तुं शक्यते। स्वामी धनं स्वीकरोति, धन्यवादं करोति। स्वामी धनं स्वीकुर्वन् धन्यवादं करोति। एवमेव अन्यानि अपि वाक्यानि योजयितुं शक्यन्ते। लट लकार रूप के स्थान पर शत्रंत प्रयोग कैसे किया जाता है यह भी आप जान गए होंगे। पद्माकरं दिनकरो विकचीकरोति, चन्द्रो विकासयति कैरवचक्रवालम्। नाभ्यर्थितो जलधरोऽपि जलं ददाति, सन्तस्वयं परहिते निहिताभियोगाः। सन्तस्वयं परहिते निहिताभियोगाः।
दिनकरं दिनकरो विकचीकरोति चन्द्रो विकासयति कैरवचक्रवालम् नाभ्यर्थिता जलधरोऽपि जलं ददाति सन्तस्वयं परहिते निहिताभियोगाः सन्तस्वयं परहिते निहिताभियोगाः। सुभाषितस्य अर्थः सूर्यः सरोवरे स्थितानि पद्मानि विकासयति, तदर्थं सः प्रार्थितः न भवति। एवं रात्रौ चन्द्रः कुमुदिनी समूहं विकासयति, सोऽपि अप्रार्थितः एव तत् करोति। मेघाः जलं वर्षन्ति, तदर्थं तेऽपि प्रार्थिताः न भवन्ति। एवमेव लोके सत्पुरुषाः सर्वदा अप्रार्थिताः एव परहितं कुर्वन्ति। सुभाषित का अर्थ सूर्य कमल को विकसित करता है, चंद्रमा कुमुदिनी को विकसित करता है, मेघ बिना मांगे ही जल देता है। इसी प्रकार सज्जन हमेशा दूसरों की भलाई करते हैं, परोपकार ही उनका जीवन होता है। इदानीमहं काञ्चित् कथां कथयामि, शृण्वन्तु। कश्चन दरिद्रः आसीत्। सः एकदा अब्रहां लिंकन् महोदयस्य समीपं गतवान्। गत्वा वदति, भो महोदय, अहं बहु दरिद्रः अस्मि, मम समीपे किञ्चिदपि धनं नास्ति, धर्तुं वस्त्राणि अपि न सन्ति, खादितुम् अन्नं नास्ति, कृपया किञ्चित् साहाय्यं करोतु, धनं ददातु इति प्रार्थयते। तत् श्रुत्वा लिंकन् महोदयः पृच्छति, नूनं भवान् दरिद्रः वा इति। तदानीं दरिद्रो वदति, आम्, अहं नूनं बहु दरिद्रः एव अस्मि, कृपया साहाय्यं करोतु इति पुनः प्रार्थयते। तत् श्रुत्वा लिंकन् महोदयः वदति, तर्हि भवान् एवं करोतु, भवतः हस्तद्वयम् अस्ति किल, तत् मह्यम् अर्पयतु, तन्निमित्तम् अहं भवते $1,00,000 परिमितं धनं दास्यामि इति वदति। एतत् श्रुत्वा चकितः दरिद्रः, किं भोः, मम हस्तौ मम अत्यमूल्ये अङ्गे स्तः, एतौ अहं कथं दातुं शक्नोमि? धनस्य कृते अहं मम अङ्गे न दातुम् इच्छामि इति वदति। तदानीं लिंकन् महोदयः वदति, यदि हस्तौ दातुं न इच्छति तर्हि पादौ ददाति वा इति पृच्छति। तस्य कृते अहं $2,00,000 परिमितधनं दातुं शक्नोमि इत्यपि वदति। तदानीं दरिद्रः वदति, किं भोः, पूर्वं हस्तौ पृष्टवान्, यथा हस्तौ मम अमूल्यौ स्तः तथा मम पादावपि अमूल्यावेव, तौ अहं कथं दास्यामि इति वदति। तदानीं लिंकन् महोदयः पुनरपि वदति, यदि हस्तौ वा पादौ वा न दातुम् इच्छति तर्हि भवतः नेत्रे मह्यम् अर्पयतु, तत्कृते अहं $10,00,000 परिमितं धनं दातुम् इच्छामि। तेन धनेन भवतः दरिद्रता अपगच्छति, भवान् सुखेन जीवितुम् अर्हति इति वदति। इदानीं तु दरिद्रः आतङ्केन वदति, किं भोः, भवान् मम अत्यमूल्यानि अङ्गानि एकैकं कृत्वा पृच्छति, नेत्रे दत्वा अहं द्रष्टुमपि न शक्नोमि, मम जीवनमपि दुर्भरं भवेत्, कथमहं जीवानि नेत्रे विना इति पृच्छति।
यदि भवान् बहुधनं दास्यति चेदपि मम अत्यमूल्यानि अङ्गानि यथा कथञ्चित् अहं न दातुम् इच्छामि इत्यपि वदति। तदानीं लिङ्कन् महोदयः वदति, भवतः समीपे धनं नास्ति इति वदति भवान्, परन्तु एतानि भगवता दत्तानि अङ्गानि अत्यमूल्यानि अङ्गानि भवतः सन्ति किल, एतानि उपयुज्य भवान् बहुधनं सम्पादयितुम् अर्हति। एतत् श्रुत्वा दरिद्रस्य ज्ञानोदयः जातः। सः लिङ्कन् महोदयं क्षमां याचितवान्, उक्तवान् च, इतः परम् अहं कदाचित् भिक्षां न याचे, परिश्रमेण धनं सम्पादयामि इति उक्त्वा निर्गतः। लिङ्कन् महोदयस्य मुखे मन्दहासः प्रसृतः। धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे, तब तक के लिए धन्यवाद।